आदोऽस्येहां भवात्मनः ततो विश्वं यक्रामतो स्यासनानसने देवां यज्ञमतन्वताः वसन्तो अस्यासीधा त्रिसप्तः समिदः हृताः देवां यज्ञं तन्वानाः अबद्धं पुरुषं वसम् पुरुषं जातमग्रतः तेन धेवा अयाज्ञं सर्वहुतः अजस्वामाणि जग्निरे सन्धाजं सुजग्निरे तस्मात् अजायतः तस्मात् अजायन्त एकेतो ओम नमः शिवाय वापुह जग्निरे ओम नमः शिवाय ओम नमः शिवाय ओम नमः शिवाय ओम नमः शिवाय।